समर्पयामि पुष्पदक्षिणान् समर्पयामि विष्णु शिवात्मिकाय नमः त्रिकालज्ञान संपन्नाय नमः भुवनेश्वर्यै नमः ओम श्री महादेवाय विप्राणां सकलामोक्तभजनां मुमुषां श्रीमद्ग्राम निवासिनां परिणमः कर्तुं समुच्चाहिनाम् आशीर्वादमहं करोमि विदुषां सब्रह्म घोषान्वयं सब्रह्म ब्रह्मकुल परिपूर्णो भवतु देशाधिपो राजा अखिल भुवन भूपाल मौली बालालंकृतो अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदिलाण्डकोटि ब्रह्माण्ड नायकस्य देवदेवस्य पुरुषोत्तम दक्षिणार्थम् अवतीर्णस्य श्री लक्ष्मी नृसिंहस्वामिनः नित्योत्सव पक्षोत्सव मासोत्सव यंत्रोत्सव पवित्रोत्सव पल्लवोत्सव धूपोत्सव दीपोत्सव दमनोत्सव ढोलोत्सव मालिकोत्सव गरुडोत्सव तिरुकल्याण महोत्सव ब्रह्मोत्सव निर्विघ्नाः निर्वच्छिन्नाश्च भूयासुति भवन्तो महन्तो गृह्णन्तु श्री नृसिंहाय मङ्गलम् मङ्गलाशासनवरे मदाचार्य पुरोगमैः सर्वैष्टपूर्वै राजायै सम्प्रदायास्तु मङ्गलम् राधात्रिवास गोविन्द స్వామివారి చూసుకుంటూ స్వామివారి దర్శనానికి వెళ్ళాలి. దర్శన అనంతరం కొండ కింద స్వామివారి